फलम अस्ति, फलम नास्ति। लेखनी अस्ति, लेखनी नास्ति। चषकः अस्ति, जलम नास्ति, जलम नास्ति। धनस्यूतः, धनस्यूतः अस्ति, धनं नास्ति, धनं नास्ति। बुद्धिः नास्ति, बुद्धिः अस्ति, बुद्धिः अस्ति, अस्ति नास्ति। कृष्णफलकम् अस्ति, पुस्तकम् अस्ति। कृष्णफलकम् अत्र अस्ति, पुस्तकं तत्र अस्ति। कृष्णफलकम् अत्र अस्ति, पुस्तकं तत्र अस्ति। पुस्तकम् अत्र अस्ति, कृष्णफलकं तत्र अस्ति। रामकृष्णः तत्र अस्ति। रामकृष्णः कुत्र अस्ति? बालगंगाधरतिलकः कुत्र अस्ति? राजेन्द्रप्रसादः कुत्र अस्ति? अंबेडकरः कुत्र अस्ति? उत्तमम्। आसन्दः तत्र अस्ति। आसन्दः कुत्र अस्ति? सरस्वती कुत्र अस्ति? उत्तमम्। दिनकरः कुत्र अस्ति? दिनकरः तत्र अस्ति। दिनकरः अत्र अस्ति। उदयनः अत्र अस्ति। दिनकरः कुत्र अस्ति? दिनकरः अत्र अस्ति। उत्तमम्। श्रेयसः कुत्र अस्ति? श्रेयसः अत्र अस्ति। शान्तला कुत्र अस्ति? शान्तला अत्र अस्ति। चन्द्रिका कुत्र अस्ति? चन्द्रिका अत्र अस्ति। राजेश्वरी कुत्र अस्ति? राजेश्वरी अत्र अस्ति। इन्दुशेखरः कुत्र अस्ति? इन्दुशेखरः अत्र अस्ति। उपनेत्रं कुत्र अस्ति? उपनेत्रम् अत्र अस्ति। कुत्र अस्ति? अत्र अस्ति। बहु समीचीनम्। लेखनी कुत्र अस्ति? लेखनी अत्र अस्ति। युतकं कुत्र अस्ति? युतकम् अत्र अस्ति। धनं कुत्र अस्ति? धनम् अत्र अस्ति। समीचीनम्। कङ्कणं कुत्र अस्ति? कङ्कणम् अत्र अस्ति। कण्ठहारः कुत्र अस्ति? घण्टाहारः अत्र अस्ति। तिलकं कुत्र अस्ति? तिलकम् अत्र अस्ति। करवस्त्रं कुत्र अस्ति? करवस्त्रम् अत्र अस्ति। धनस्यूतः कुत्र अस्ति? धनस्यूतः अत्र अस्ति। घटी कुत्र अस्ति? घटी अत्र अस्ति। घटी अत्र अस्ति। घटी कुत्र अस्ति? घटी अत्र अस्ति। बहु समीचीनम्। सरस्वती तत्र अस्ति। जवनिका, जवनिका, जवनिका तत्र अस्ति। जवनिका कुत्र अस्ति? जवनिका तत्र अस्ति। उदयनः अत्र अस्ति। वायुः सर्वत्र अस्ति। वायुः कुत्र अस्ति? वायुः सर्वत्र अस्ति। भगवान् सर्वत्र अस्ति। भगवान् कुत्र अस्ति? भगवान् सर्वत्र अस्ति। प्रकाशः कुत्र अस्ति? प्रकाशः सर्वत्र अस्ति। आकाशः कुत्र अस्ति? आकाशः सर्वत्र अस्ति। चषकः, चषकः अस्ति। चषकः अत्र अस्ति। जलं नास्ति। जलम् अन्यत्र अस्ति। अत्र नास्ति, अन्यत्र अस्ति। जलम् अन्यत्र अस्ति। भवतः मित्रं कुत्र अस्ति? मम मित्रम् अन्यत्र अस्ति। उत्तमम्।
भवतः वाहनं कुत्र अस्ति? मम वाहनम् अन्यत्र अस्ति। भवत्याः पुत्री कुत्र अस्ति? मम पुत्री अन्यत्र अस्ति। भवत्याः पतिः कुत्र अस्ति? मम पतिः अन्यत्र अस्ति। भवत्याः सखी कुत्र अस्ति? मम सखी अन्यत्र अस्ति। उत्तमं। जलं कुत्र अस्ति? जलम् अन्यत्र अस्ति। अन्यत्र अस्ति। पुरुषाः एकत्र उपविशन्ति। पुरुषाः एकत्र उपविशन्ति। महिलाः एकत्र उपविशन्ति। महिलाः एकत्र उपविशन्ति। इदानीम् अहं वदामि, अभिनयं करोमि, भवन्तः अपि वदन्तु, अभिनयं कुर्वन्तु। अत्र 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 तत्र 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 कुत्र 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 सर्वत्र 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 अन्यत्र अन्यत्र एकत्र एकत्र अत्र तत्र कुत्र सर्वत्र अन्यत्र एकत्र। अब तक हम इन शब्दों को समझ चुके हैं। अब हम आपको एक सुभाषित सुनाएंगे। सुभाषित का संस्कृत साहित्य में अपना ही एक स्थान है, जिनमें महापुरुषों के आदर्श निहित होते हैं। तो सुनिए एक सुभाषित और इसको समझने का थोड़ा सा प्रयास कीजिए। संस्कृत साहित्ये सुभाषितानां नितरां वैशिष्ट्यम् अस्ति। सुष्ठु भाषितं सुभाषितम्, उत्तमं वचनमेव सुभाषितम्। अपारः जीवनानुभवः सुभाषितेषु निहितः भवति। वयम् इदानीम् एकं संस्कृत सुभाषितं शृणुमः। उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवमस्ति। मनुष्यः प्रयत्नं न करोति चेत् किमपि फलं न सिद्ध्यति। केवलम् इच्छाः सन्ति चेत् कार्यं न सिद्ध्यति। सिंहः अत्यन्तं बलवान् अस्ति, सः मृगराजः अस्ति, तथापि सिंहः प्रयत्नं करोति चेदेव आहारं प्राप्नोति। मृगः आगत्य स्वयमेव सिंहस्य मुखे न पतति। एवमेव प्रयत्नं न कुर्मः चेत् किञ्चिदपि फलं न सिद्ध्यति। वयमपि अवश्यं प्रयत्नं कुर्मः। तात्पर्य, प्रयत्न से मनुष्य का काम फलता है, इच्छा मात्र से कुछ नहीं प्राप्त होता। जिस प्रकार सिंह कितना भी बलवान हो, परंतु अपना पेट भरने के लिए उसे प्रयत्न करना ही पड़ता है। अहम् इदानीम् एकां कथां वदामि। लघु कथा, सरला कथा अस्ति। संस्कृतेन कथा श्रवणेन भाषाभ्यासः शीघ्रं भवति। भवन्तः सावधानेन कथां शृण्वन्तु। एकः काकः अस्ति। सः काकः तृषितः अस्ति। तस्य बहु पिपासा भवति। जलं पातव्यम् इति इच्छा भवति। काकः जलस्य अन्वेषणं करोति। अत्र पश्यति,
तत्र पश्यति, सर्वत्र पश्यति, कुत्रापि जलं नास्ति। काकः अग्रे अग्रे गच्छति, दूरे एकं घटं पश्यति। काकस्य बहु सन्तोषः भवति। सः घटस्य समीपं गच्छति, घटस्य उपरि उपविशति, पश्यति। घटे जलम् अस्ति, किन्तु स्वल्पं जलम् अस्ति। काकः जलं पातुं न शक्नोति। किं करोमि इति चिन्तयति। सः काकः बुद्धिमान् अस्ति। सः अन्यत्र गच्छति, शिलाखण्डम् आनयति, घटे पूरयति। पुनः गच्छति, शिलाखण्डम् आनयति, पूरयति। एवमेव बहुवारं करोति। जलम् उपरि उपरि आगच्छति, जलं बहिः आगच्छति। काकस्य बहु सन्तोषः भवति। सः जलं पिबति, आनन्देन जलं पिबति, अनन्तरं ततः दूरं गच्छति। काकः चतुरः अस्ति खलु? चतुरः अस्ति। चतुरः काकः।